पापनाशनम् आपदां हर्ते नित्यं लक्ष्मीर्वसतु सर्वदा कस्तूरी तिलकम् विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि यतो जतः समीहसे ततो न अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु चन्द्रं वन्दते नित्यं पवित्रं पापनाशनम् आपदां हर्ते नित्यं लक्ष्मीर्वसतु सर्वदा कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपास्त्री परिवेष्टितो विजयते गोपालचूडा।